वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च नतोऽस्मि नित्यं योगेन चित्तस्य पदेन वाचा मलं शरीरस्य अमलं शरीरस्य च वैद्यकेन वैद्यकेन योपाकरोत्थं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। प्राञ्जलिरानतोऽस्मि। किञ्चिदिव गतदिने अस्माभिः पठितस्य अंशस्य ईषत् स्पर्शनं कृत्वा पुनरग्रिमभागं वयं प्रविशामः। प्रथमाध्यायस्य प्रथमे पादे पञ्चममान्निकम् अस्माभिः पठ्यमानं प्रथमं सूत्रं वर्तते ईदूदेद्विवचनं प्रर्ह्यम् इति। तत्र ईदूदेद्विवचनं प्रर्ह्यम् इत्यस्य पठनसन्दर्भे अर्थः कः चिन्तितः? ईत् ऊत् एत् इति एतेषां द्वन्द्वः ईदूदेत् ईदूदेत् यद्विवचनं तत् प्रगृह्य संज्ञां प्राप्नोति इति सूत्रस्य अर्थः कौमुदीकारेण उल्लिखितः। एवञ्च ईदूदेदित्येतत् शब्दस्वरूपस्य विशेषणम्, अतः ईदूदेदन्तं यद्विवचनं तत् प्रगृह्य संज्ञां प्राप्नोति। येन विधिष्टदन्तस्य इत्यनेन तदन्तविधिर्भवति, अतः ईदूदेदन्तम् इति लभ्यते इत्यर्थः स्वीकृतः। प्रगृह्यसंज्ञायाः किं फलं भोः इति चेत् प्लुतः प्रगृह्या अचिनित्यम् इत्यनेन विधीयमानः प्रकृतिभावः इति च दृष्टम्। उदाहरणान्यपि दृष्टानि। हरिशब्दस्य प्रथमाद्विवचने हरी एतौ इत्यवस्थायाम् ईदन्तमेतद्विवचनमस्ति इति कृत्वा प्लुतः प्रगृह्या अचिनित्यमित्यनेन अस्य प्रगृह्यसंज्ञकस्य प्रकृतिभावे हरी एतौ इति व्यस्त एव प्रयोगः सिद्ध्यति, न तु हर्येतौ इति सन्ध्याति इति अस्माभिर्दृष्टम्। एवमेव विष्णु इमौ गंगे अमु इति क्रमशः ईदूदेदित्येतस्य उदाहरणम्। तत्र ईदूदेदित्यत्र तपरकरणात् दीर्घ ईकार दीर्घ ऊकार दीर्घ एकाराणामेव ग्रहणम्, नान्यस्य वर्णस्य। तर्हि दीर्घोकारस्य दीर्घ ईकारस्य दीर्घ एकारस्य च यदा प्रगृह्यसंज्ञा विधीयते तर्हि महाभारतस्थः अयं प्रयोगः मणीवोष्ट्रस्य लम्बेते प्रियौ वत्सतरो मम इति वाक्यीयः मणीव इति प्रयोगः कथं साधनीयः इति प्रश्नः उत्पन्नः। तस्य समाधानत्वेन च तत्र मणीव इत्यत्र मणी इति द्विवचनान्तमेव, ततः अग्रे व इति शब्दो वा शब्दो वा द्रष्टव्यः। तत्र इव शब्दः नास्ति इति परिहारश्च अस्माभिर्दृष्टः। ततः भाष्ये ईदूदेद्विवचनं प्रर्ह्यं तपरकरणप्रयोजनाधिकरणम् अस्माभिरारब्धम्। तत्र प्रथमः प्रश्नः पृष्टः किमर्थमीदादीनां तपराणां प्रगृह्यसंज्ञा उच्यते। ईदादीनामित्यत्र ईदादि इत्यनेन ईत् ऊत् इति वर्णद्वयविषयकः अयं प्रश्नः इति किञ्चित् चिन्तितम् अस्माभिः। तर्हि ईत् ऊत् एत् इति स्वीकृत्यापि व्याख्यातुं शक्यते, परन्तु वास्तविकः अयं प्रश्नः ईत् ऊत् इति वर्णद्वयविषयकः। किमर्थमयं प्रश्नः उत्पन्नः इति प्रश्ने अस्माभिः तत्र पक्षद्वयं चिन्तितं। वर्णानां गुणानां पक्षे अर्थात गुणाः भेदकाः इति कश्चित् पक्षः अस्ति, गुणाः अभेदकाः इत्यपि पक्षः अस्ति, जातिः पदार्थः इत्यपि पक्षः अस्ति। व्यक्तिपक्षे गुणाः भेदकाः अभेदकाः इति मतद्वयं, ततः परञ्च जातिः पदार्थः जातिपक्षः अपरः इति। तत्पक्षद्वयेपि अत्र तपरकरणस्य प्रयोजनमस्ति वा न वा इति किञ्चित् चिन्तितम्। तथा च व्यक्तिपक्षे ईदूतोः तपरयोः उपादानं किमर्थं भवितुमर्हति? भिन्नकालस्य निवृत्त्यर्थं भवितुमर्हति इति प्रश्ने तदर्थमपि तपरकरणं नापेक्षितं। किमर्थम्? अणुदित्सवर्णस्य च प्रत्ययः इति सूत्रेण अविधीयमानः अण् इत्यनेन माहेश्वरसूत्रीयः वर्णः एव सवर्णग्राहकः नान्यः इत्युच्यते।
एवञ्च अणुदित्सूत्रेण सवर्णग्राहकत्वं तावत् माहेश्वरसूत्रपठितस्यैव अस्ति नान्यस्य इति कृत्वा व्यक्तिपक्षे ईदूतोः तपरस्य उपादानं भिन्नकालस्य निवृत्त्यर्थं नापेक्षितम् इत्युक्तम्। ततः परं गुणान्तरयुक्तस्य संग्रहार्थम् ईदूदे द्विवचनं प्ररिह्यम् इति सूत्रे तपरकरणम् अपेक्षितं वा इति प्रश्नः पृष्टः। तर्हि गुणान्तर संग्रहार्थमित्यनेन गुणाः भेदकाः इति पक्षः स्वीकृतः। तर्हि व्यक्तिपक्षे गुणानां भेदकत्वात् तेषाम् ईकारेण ग्रहणं न प्राप्नोति। तस्मात् एतत् तपरकरणं तपरस्तत्कालस्य इत्यत्र तपरकरणं गुणान्तरयुक्तस्य संग्रहार्थं भवतु इति प्रश्नः पृष्टः। तत्र तपरस्तत्कालस्य इत्यत्र पक्षद्वयमस्ति। ईदूदे द्विवचनं अत्र अणुदित्सवर्णस्य च प्रत्ययः इति सूत्रात् अण्ग्रहणम् अनुवर्तते, अण्ग्रहणं नानुवर्तते इति पक्षद्वयमस्ति। तत्र एवञ्च पक्षद्वयवत्वात् तपरस्तत्कालस्य इति विधिसूत्रमिति केचन अभिप्रयन्ति, केचन किं कुर्वन्ति नियमसूत्रमिति स्वीकुर्वन्ति। तर्हि वयं तु एवं किञ्चित् विश्लेषणं कर्तुं शक्नुमः। माहेश्वरसूत्रे वर्तमानानां वर्णानां कृते यदि तपरकरणं तर्हि तत् नियमार्थं, माहेश्वरसूत्रे ये वर्णाः न सन्ति तेषां कृते तपरकरणं चेत् तत् किं कर्तुं गुणान्तरस्य संग्रहार्थं विध्यर्थम् अन्यस्य गुणस्य संग्रहार्थं तपरकरणम् इति पक्षद्वयमस्ति। एवञ्च तदर्थं भवतु वा गुणान्तरस्य ग्रहणार्थं तपरकरणं भवतु वा इति प्रश्नः। तदानीमुच्यते गुणाः भेदकाः उदात्तादीनां भेदकत्वात् गुणान्तरयुक्तानां सवर्णानां ग्रहणार्थमपि एतत् तपरकरणं नोपपद्यते। एवञ्च तपरकरणस्य व्यक्तिपदार्थपक्षे गुणाः अभेदकाः इति कृत्वापि प्रयोजनं नास्ति, गुणाः भेदकाः इति कृत्वापि प्रयोजनं नास्ति। एवञ्च पक्षद्वयेपि व्यक्तिपक्षे वर्तमानपक्षद्वये अपि तपरकरणस्य किमपि प्रयोजनं नास्ति इति प्रश्नकर्तुराशयः। अस्तु, जातिपक्षे कः प्रश्नः? जातिपक्षे अपेक्षितं खलु तपरकरणम् इति चेत् जातिपक्षे किमर्थमपेक्षितं तपरकरणं? जातिपक्षे भिन्नकालस्य व्यावृत्त्यर्थं तपरकरणम् अपेक्षितं। यतोहि इत्वजातिमन्तः सर्वेपि वर्णाः गृहीताः भविष्यन्ति, तथा न भवेत्, तदर्थं तपरकरणम् अपेक्षितं जातिपक्षे इति प्रश्नः पृष्टः। तदानीम् उत्तरमुक्तं, भोः अत्र ई इति दीर्घः निर्दिष्टः अस्ति, ऊ इति दीर्घः निर्दिष्टः अस्ति, तेन एव अवगम्यते ह्रस्वः अत्र नापेक्षितः। यदि ह्रस्वोऽपि अपेक्षितः इत्यनेन ह्रस्वस्यापि ग्रहणं जातिपक्षेण साधनीयं स्यात्, तर्हि इ इति ह्रस्वमेव उच्चारयेत्, अर्धन्यूनत्वं भवति इति कृत्वा। यतोहि ईकारस्य मात्राद्वयम्, इकारस्य एकमात्रा। तर्हि एकमात्रायाः कालस्य न्यूनता भवति। लाघवेन पुत्रोत्सवं मन्यन्ते वैयाकरणाः इति कृत्वा ह्रस्व इकारमेव उच्चारयेत्। अतः ह्रस्वस्य ग्रहणं तु दीर्घ ईकारेण प्राप्नोति इति शङ्का कर्तुं न शक्यते। अतः जातिपक्षे दीर्घ ईकार निवृत्त्यर्थमपि तपरकरणं नापेक्षितम्। अस्तु, प्लुतस्य व्यावृत्त्यर्थम् इति वदामः। भोः, प्लुतस्य व्यावृत्तिः नैव इष्टा। तपरकरणेन प्लुतस्य व्यावृत्तिः नैव इष्टा। प्लुतस्यापि प्रकृतिभावः इष्यते एव। प्लुतानां तु इष्यते एव प्रगृह्य संज्ञा इति तत्र कैयटः किञ्चित् उक्तवान्। एवञ्च भवतः तपरकरणं यदस्ति तत् किमपि प्रयोजनं न जनयति, किन्तु जातिपक्षे दोषमेव जनयति। एवञ्च प्लुतस्य प्रगृह्यसंज्ञा न प्राप्नोति इति रूपं दोषमेव जनयति खलु इति आशयं मनसि निधाय भाष्यकारेण प्रश्नः उत्थापितः।
कः प्रश्नः? ईदादीनां तपरकरणं किमर्थम् इति प्रश्नः। किमर्थम् ईदादीनां तपरसानां प्रगृह्य संज्ञा उच्यते इति प्रश्नः पृष्टः। ततः परम् उत्तरं किं दत्तं? तपरस्तत्कालस्येति तत्कालानां सवर्णानां ग्रहणं यथा स्यात् केषाम् उदात्तानुदात्तस्वरितानाम् इत्युक्तम्। इदं समाधानं कस्मिन् पक्षे? जातिपक्षे नेदं समाधानं, किन्तु व्यक्तिपक्षे गुणाः भेदकाः इत्यस्मिन् पक्षे भाष्ये एतत् समाधानं। मया ह्यः अपि उक्तं गुणाः अभेदकाः इति पक्षः अथवा जातिः पक्षः इति अयं सिद्धान्तितः पक्षः, अथापि चर्चायां तावत् अन्येऽपि पक्षाः स्वीक्रियन्ते। तर्हि अत्र इदानीं सूत्रकारेण तपरकरणं कृतमस्ति, तस्य साक्षात् प्रयोजनं कस्मिन् पक्षे वक्तुं शक्यते इति चेत् गुणाः भेदकाः व्यक्तिः पदार्थः इति व्यक्तिपक्षे समाधानं यच्छति भाष्यकारः। तपरस्तत्कालेसि तत्कालानां सवर्णानां ग्रहणं यथा स्यात् इति। पश्यन्तु, एतत् पङ्क्त्या अस्माभिरवगम्यते तपरस्तत्कालस्य इति सूत्रं विधिसूत्रमपि इति। न केवलं नियमसूत्रं किन्तु विधिसूत्रमपि। एवञ्च तपरस्तत्कालस्य इति सूत्रे अण्पदम् अनुवर्तते। एवञ्च ईदूतोः तपरसत्वे तपरसूत्रेण तत्कालानाम् उदात्त अनुदात्त स्वरितानामपि ग्रहणं संभवति। एवं ग्रहणार्थं तादृश उदात्तानुदात्त स्वरित धर्मवतां दीर्घ ऊकार दीर्घ ऊकाराणाम् अपि किमर्थं? प्रगृह्य संज्ञायाः प्राप्त्यर्थं किं करणीयं? तपरस्तत्कालस्य इत्यनेन क्रियमाण ग्रहणार्थम् अस्माभिः तपरकरणं कर्तव्यम् इत्युक्तम्। एकक्षणं। द्रष्टुं शक्यते वा? आं महोदय, धन्यवादः। मया एतद् विस्मृतम्। एवञ्च किमुक्तं? तपरस्तत्कालस्य इत्यनेन उदात्तानुदात्तस्वरितानां प्रगृह्य संज्ञा भवेत् इत्येतदर्थम् अत्र सूत्रे किं क्रियते? तपरेण निर्देशः क्रियते। तर्हि इदमुत्तरं कस्मिन् पक्षे इत्युक्तं मया? व्यक्तिपक्षे गुणाः भेदकाः इति पक्षे। गुणाः एतद्गुणवान् अन्यः अपरगुणवान् अन्यः इति यदा भेदः कल्प्यते तदानीं दीर्घेण ईकारेण अत्र कीदृशः पठितः? अत्र तु सूत्रे उदात्तः पठितः इव भाति। अस्माकं स्वरसहितपाठस्य अदृष्टत्वात् तर्हि उदात्तः इति स्वीकुर्मश्चेत् अनुदात्तस्य स्वरितस्य च ईकारेण ग्रहणं न प्राप्नोति। तदर्थमत्र सूत्रे तपरकरणं क्रियते इत्युक्तम्। ततः परं पुनः प्रश्नः अस्ति, प्रयोजनमेतत् किमिदं प्रयोजनं वा? एतस्य प्रयोजनत्वं वक्तुं शक्यते वा इति पुनः प्रश्नः पृष्टः। तदानीम् उत्तरं वदति, किं तर्हि प्लुतानां तु प्रगृह्य संज्ञा न प्राप्नोति इति। पश्यन्तु, स्पष्टं वदन् अस्ति भाष्यकारः, भोः भवान् तपरकरणं कुर्वन् अस्ति, तपरकरणेन किमपि प्रयोजनं न भवदस्ति, परन्तु दोषः एव भवन् अस्ति। कः दोषः भोः इति चेत् तपरस्तत्कालस्य इति सूत्रेण किं क्रियते? तत्कालस्य ग्रहणं प्राप्यते। तर्हि दीर्घः उदात्तः अनुदात्तस्वरितश्च प्रगृह्य संज्ञां प्राप्नोति, प्लुतस्य प्रगृह्य संज्ञा न प्राप्नोति। परन्तु प्लुतेऽपि प्रगृह्य संज्ञा अस्माकम् इष्टा अस्ति। तर्हि प्लुते अपेक्षित प्रगृह्य संज्ञायाः प्राप्त्यर्थं मार्गः कोऽपि नास्ति। तर्हि प्लुते अपेक्षित प्रगृह्य संज्ञा प्राप्त्यर्थं भवता तपरकरणं क्रियते चेत् दोषः एव आपद्यते इति प्रश्नः। अस्ति प्रयोजनमेतत् किं तर्हि प्लुतानां तु प्रगृह्य संज्ञा न प्राप्नोति इत्युक्तम्।
किं कारणम् इति प्रश्नः। किमर्थं भो न प्राप्नोति? प्लुतानां वै प्राप्नोति, किं कारणम् इति प्रश्ने अतत्कालत्वात् न हि प्लुतास्तत्कालाः इति उत्तरम् यच्छति। तर्हि तपरः किं करोति? तत्कालस्य ग्रहणं प्रापयति। प्लुतानां तु तत्कालत्वं नास्ति, भिन्नकालाः अस्ते। तर्हि भिन्नकालानां ग्रहणं न प्राप्नोति। तस्मात् प्लुतस्य प्रर्ह्यसंज्ञा तपरं कृत्वा भवद्भिः साधयितुं न शक्यते। अत्र पश्यन्तु, कैयटः किञ्चिदिव उल्लिखति। किमस्ति? व्यक्तिः पदार्थः इति पक्षे किं व्यक्तिपक्षाश्रयणात् अयं दोषः न तु तपरत्वात् इति किञ्चित् उल्लिखति। पश्यतु, व्यक्तिपक्षाश्रयणात् अयं दोषः न तु तपरत्वात्। तर्हि किञ्चित् तत्र इतोपि सूक्ष्मतां कैयटः दर्शयति। भवद्भिः व्यक्तिपक्षमाश्रित्य गम्यमानम्, अतः इमे क्लेशाः। तपरकरणं कृतमिति कृत्वा क्लेशः नास्ति। तपरकरणं कृत्वापि तत् किमपि कर्तुं शक्येत, परन्तु व्यक्तिपक्षः आश्रितः, अस्माकं तु जातिपक्षः आश्रयणीयः अस्ति इति तद् अग्रे यदग्रे भाष्यकारः निरूपयितुमिच्छति तादृशं हिण्ट्स् इति यद्वदामः तदा तदा कैयटः मध्ये मध्ये लिखन् भवति। तर्हि तत् वयं भाष्यस्य आशयमेव पश्यामश्चेत् भाष्यं किं वदति? इदानीं यदि तपरकरणं क्रियते तर्हि किं नास्ति, उच्चारित समकालस्यैव ग्रहणं न तु उच्चारित विषमकालस्य इति कृत्वा प्लुतस्य प्रर्ह्यसंज्ञा न प्राप्नोति। प्रर्ह्यसंज्ञायाः अभावे प्रकृतिभावोऽपि न सिद्ध्यति इति प्रश्नः। तदानीम् उत्तरं दीयते। किम् उत्तरं दीयते? तत्र किमस्ति? अतत्कालत्वात् न हि प्लुतास्तत्कालाः इत्यर्थः। तदानीं प्रश्नः पृच्छ्यते, भोः असिद्धः प्लुतः तस्यासिद्धत्वात् तत्काला एव भवन्ति इति भक्ति। अस्याः पङ्क्तेः ज्ञानार्थम् अस्माभिः किञ्चिदिव अधिकं चिन्तनीयं भवति। असिद्धः प्लुतः तस्यासिद्धत्वात् तत्काला एव भवन्ति। भवद्भिः ज्ञायते एव पूर्वत्रासिद्धमिति किञ्चित् सूत्रमस्ति। तन् किं करोति? सपादसप्ताध्यायीं प्रति त्रिपाद्यसिद्धा, त्रिपाद्यामपि पूर्वं प्रति परं शास्त्रम् असिद्धम् इति असिद्धत्वं व्यपदिशति। तर्हि अत्र एतस्य अर्थः वक्तव्यो वा? अपेक्षितं चेत् एकं दृष्टान्तं दास्यामि। तत् सूत्रं कथं कार्यं करोति इति चेत्, भवन्तः फिल्म् थियेटर्स् तु जानन्ति एव। तर्हि एवं चिन्तयन्तु, थियेटर् मध्ये तत्र ABCD इति रूपेण क्रमशः रोल् भवति, सीट्स् भवन्ति। यदा लैट् आफ् भवति, प्रकाशः आफ् भवति, चित्रम् आरभ्यते, तदानीं कोऽपि अवगन्तुं न शक्नोति स्वस्य पृष्ठे कः अस्ति। सर्वेपि स्वपुरतः वर्तमानमेव पश्यन्तः भवन्ति। एतत् समाना स्थितिर्भवति पूर्वत्रासिद्धमिति अधिकारस्य सत्त्वे। कथमस्ति? इदानीं तत्र विभागद्वयमस्ति, बाल्कनी पुनः गान्धी क्लास् इति वा किमपि उच्यते अधः। तर्हि बाल्कनी मध्ये वर्तमानाः सर्वे त्रिपादीस्थाः योगाः, ततः अधः वर्तमानाः सर्वे सपादसप्ताध्यायीस्थाः। तर्हि सपादसप्ताध्यायीस्थानाम् अधः वर्तमानानां जनानां कृते तु उपरि के सन्ति इत्यस्य पूर्णतया ज्ञानं नास्ति, किमपि ज्ञानं नास्ति। परन्तु उपरि त्रिपाद्यां ये सन्ति तेषाम् एवं स्थितिरस्ति, पुरतः वर्तमानस्य कृते पृष्ठतः वर्तमानस्य ज्ञानं नास्ति, परन्तु पृष्ठतः वर्तमानः पूर्वं वर्तमानं जानाति। एवमेव अत्र वर्तमानः अधः के सन्ति इत्यपि अवगन्तुं शक्नोति इति एवं दृष्टान्तेन वयं किञ्चित् पूर्वत्रासिद्धमिति सूत्रं कथं कार्यं कर्तुं शक्नोति इति वक्तुं शक्नुमः। तर्हि कथं भवति? त्रिपादी एकत्र स्थितः, त्रिपाद्याः पूर्णः अंशः सपादसप्ताध्यायीं प्रति असिद्धः। त्रिपाद्यामपि किं भवति? अधिकारसूत्रमेतत्। अतः त्रिपाद्यामपि प्रत्येकं सूत्रं गत्वा वदति। किमस्ति? न लोपः प्रातिपदिकान्तस्य इति सूत्रमस्ति। प्रातिपदिकान्तस्य नकारस्य लोपः स्यात्, प्रातिपदिकसंज्ञकं यत् पदं तदन्तस्य लोपः स्यात् इति अर्थः उक्तः।
ततः परं तत्र आगत्य वदति इदमितः पूर्वमसिद्धम्। तर्हि 12 वा किमपि एवं सूत्रमस्ति न लोभः प्रातिपदिकान्तस्य, ततः 11 सूत्राणि वा ततः पूर्वं वर्तमानानि सर्वाणि सूत्राणि एतत् सूत्रं ज्ञातुं न शक्नुवन्ति इति स्थितिः। किमर्थम् एतत् सर्वम् उच्यते इति चेत् प्लुतविधायकानि सूत्राणि सर्वाणि त्रिपाद्यां वर्तन्ते। तत्र अधिकारः वाक्यसटेः प्लुत उदात्तः इत्यधिकृत्य प्रत्यभिवादे शूद्रे दूराद्धूते च इत्यादिः इङ्ग्रियते प्लुतः विधीयते। एवं प्लुतविधानं त्रिपाद्यामस्ति इति कृत्वा सपादसप्ताध्यायी सूत्रदृष्ट्या प्लुतः जातः इत्येव न ज्ञायते। किमस्ति? हरि एतौ इति अस्ति। हरि एतौ इत्यवस्थायां यदि हरि इत्यत्र ईकारस्य प्लुतः क्रियते सः प्लुतः ईदूदे द्विवचनं प्ररह्यम् इति सूत्रस्य कृते नैव ज्ञायते। तर्हि अस्माकमत्र शास्त्रासिद्धत्वपक्षः। तर्हि अत्र किमपि सूत्रमागत्य द्विमात्रां निष्कास्य त्रिमात्रामत्र सम्पादयति इति रूपज्ञानमेव नास्ति। तर्हि यदि ज्ञानमेव नास्ति, अत्र त्रिमात्रिकः जातः इति ज्ञानमेव नास्ति, तर्हि तत् सूत्रं किं चिन्तयति? इदानीमपि द्विमात्रिकः एव अस्ति इति चिन्तयति। द्विमात्रिकः इत्युक्ते दीर्घः एव ईत् इत्यनेन तपरेण सः एव स्वीकृतः। तस्मात् अत्र यः पूर्वमासीत् तस्यैव बुद्धिः सूत्रस्य अस्ति। पृष्ठतः क्रियमाणस्य कार्यस्य ज्ञानं न वर्तते ईदूदे द्विवचनं प्ररह्यम् इति सूत्रस्य कृते। ज्ञानाभावात् किं भवति? प्लुतस्यापि प्ररह्यसंज्ञा भवति। अवगतमिति भावयामि। अत्र द्विमात्रिकस्य स्थाने यदस्माभिः प्लुतं कृत्वा त्रिमात्रिकत्वं सम्पाद्यते तत्र त्रिमात्रा कृता इति ज्ञानमेव नोत्पद्यते चेत् सूत्रदृष्ट्या अत्र द्विमात्रः एव अस्ति। द्विमात्रः कः? ईत्। तर्हि ईदिति तपरकरणेन सः गृहीतः। तस्मात् प्लुतस्य असिद्धत्वात् किं भवति? प्लुतस्य स्थानेपि दीर्घः अयम् इति विचिन्त्य इदं सूत्रं किं करोति? प्रहृह्यसंज्ञां शास्ति। अतः तपरकरणे कृते कोऽपि दोषो नास्ति इति समाधानं दत्तम्। पश्यन्तु किमुक्तं? तपरस्तत्कालस्य इति तत्कालानां सवर्णानां ग्रहणं यथा स्यात् केषाम् उदात्तानुदात्तस्वरितानाम् इत्युक्तं प्रथमतया। ततः परं पृष्टम् अस्ति प्रयोजनमेतत्। किं तर्हि? प्लुतानां तु प्ररह्यसंज्ञा न प्राप्नोति। भवान् प्रयोजनं वक्तुं प्रवृत्तः दोषं खलु कुर्वन्नस्ति तपरत्वं कृत्वा इति पृष्टे किमर्थं? कः दोषः इति पृच्छति। किं कारणम्? अतत्कालत्वात् न हि प्लुतास्तत्कालाः इत्युत्तरं दत्तं। ततः परं सः यः तपरत्वम् अपेक्षते इति इच्छति सः किं वदति? उत्तरं यच्छति तदर्थं। भोः प्लुतानाम् अतत्कालत्वेपि प्रगृह्यसंज्ञा सिद्धा भवति। कथं? कथमित्युक्ते असिद्धः प्लुतः, तस्य प्लुतस्य असिद्धत्वात् ईदूदे द्विवचनं प्ररह्यमिति सूत्रदृष्ट्या इदानीमप्यत्र कः अस्ति? दीर्घ एव अस्ति। तर्हि दीर्घस्य सत्त्वात् दीर्घं दृष्ट्वा तत् किं करोति? प्ररह्यसंज्ञां साधयति। तस्मात् कोऽपि दोषो नास्ति इत्युक्तम्। तर्हि तपरकरणम् अपेक्षितमिति सिद्धम्। तपरत्वे क्रियमाणेपि दोषो नास्ति। अतः सूत्रं यथा अस्ति तद्वदेव भवतु इति उक्ते इदानीं पुनश्चर्चा क्रियते। भोः भवता उक्तं सत्यं। किं? प्लुतः त्रिपाद्यामस्ति, सः असिद्धः भवति। अतः प्लुतस्य असिद्धत्वात् द्विमात्र एव अस्ति इति विचिन्त्य प्लुतस्य कृतेपि प्ररिह्यसंज्ञा क्रियते। तेन इष्टसिद्धिर्भवति, प्रकृतिभावः भविष्यति इत्युत्तरं दत्तम्।
भोः एवं नास्ति परन्तु अत्र उत्तरं यच्छति भाष्यकारः सिद्धः प्लुतः स्वरसन्धिषु इति। भोः भवता इदानीं किमुक्तम् असिद्धः प्लुतः इति स्वीकृत्य उक्तम् एवं नास्ति प्लुतः त्रिपाद्यां वर्तमानोऽपि सिद्धः भवति। कथं सिद्धत्वं भोः इति चेत् तद् लिखति पश्यन्तु भाष्यकारस्य शैली एषा भवति उत्तर आक्षेपोत्तर समाधान एवं रूपेण तर्हि अत्र पठनेन अवगम्यते सिद्धः प्लुतः स्वरसन्धिषु कथं ज्ञायते सिद्धः प्लुतः स्वरसन्धिषु इति यदयं प्लुतः प्रवृत्त्या इति प्लुतस्य प्रकृतिभावं शास्ति कथं कृत्वा ज्ञापकं ज्ञापयति इत्युक्तम् कथं ज्ञायते इति प्रश्ने कृते उत्तरं ज्ञानमेवं भवति इत्युक्तं कथं ज्ञाप्यते इति पुनः पृच्छ्यते सतो हि कारिणः कार्येण भवितव्यं तस्मात् सिद्धः प्लुतः स्वरसन्धिषु इत्युच्यते। कः अर्थः अस्माभिर्ह्यः एव तत्सूत्रं चिन्तितं प्लुतः प्रगृह्य अचिनित्यम् इति सूत्रं किं करोति एतत् सूत्रं प्लुतस्य अचिपरतः प्रकृतिभावं शास्ति यथा आगच्छ कृष्णा अत्र गोश्चरति इति वाक्यं तर्हि आगच्छ कृष्णा इति दूराद्धूते वाक्यस्यटेः प्लुतः कृतः अयं प्लुतः अत्र गोश्चरति इति अकारे परतः प्रकृतिभावं प्राप्नोति इति किं वदति प्लुतः प्रगृह्य अचिनित्यम् इति सूत्रं वदति अत्र कृष्ण इति अकारस्य प्लुतस्य प्रगृह्य संज्ञा नास्ति केनापि विहिता तर्हि अयं केवलं प्लुतः अस्य प्रगृह्य संज्ञा नास्ति भवन्तः मनसि एतदपि किञ्चित् स्थापयेयुः केचन प्लुताः प्रगृह्य संज्ञावन्तः भवन्ति केचन प्लुताः प्रगृह्य संज्ञां नार्हन्ति तर्हि अकारस्य प्लुतः प्रगृह्य संज्ञावान् नास्ति तर्हि आगच्छ कृष्णा अत्र गोश्चरति अत्र प्रकृतिभावः किमर्थं प्रश्नः अयं प्लुतः अस्ति पुरतः अच् अस्ति प्लुतः अचि परे प्रकृत्या भवति प्लुतः प्रगृह्य अचिनित्यम् भोः प्लुतः कुत्र विधीयते त्रिपाद्यां विधीयते भवतः एतत् प्रकृतिभावविधायकं सूत्रं षष्ठे अध्याये अस्ति तर्हि प्रकृतिभावविधायकसूत्रं सपादसप्ताध्यायां वर्तते प्लुतः प्रगृह्य अचिनित्यमिति प्लुतविधानं तु वर्तते त्रिपाद्यां तर्हि त्रिपाद्यां वर्तमानेन सूत्रेण क्रियमाणस्य प्लुतस्य ज्ञानं कथं भवति सपादसप्ताध्यायां वर्तमान प्रकृतिभावविधायकसूत्रस्य कृते न भवितुमर्हति तर्हि प्लुतः प्रगृह्य अचिनित्यमिति सूत्रस्य दृष्ट्या अत्र आगच्छ कृष्ण अत्र गोश्चरति कृष्ण इति अकारान्तं ह्रस्वः अकारः अस्ति पुरतः अत्र गोश्चरति इत्यत्रापि अकारः अस्ति तस्मात् सवर्णदीर्घः भवेत् तर्हि प्लुतः प्रगृह्य अचिनित्यमिति सूत्रस्य प्रगृह्यं त्यजन्तु तस्य कार्याणि सन्ति कदाचित् प्लुतस्य प्रकृतिभावविधानं यत् क्रियते तस्य किं प्रयोजनं किमपि प्रयोजनं नास्ति किमर्थं प्रयोजनं नास्ति प्लुतविधानं यदा कदापि वा कर्तव्यं यदा कदा वा प्लुतः कर्तव्यः तत्र सूत्रमपेक्षितं तत्सूत्रं कुत्र अस्ति त्रिपाद्यामस्ति तर्हि त्रिपादीस्थसूत्रम् अस्य कृते असिद्धं तर्हि एतस्य कृते तेन क्रियमाणः प्लुतः नैव ज्ञायते न ज्ञायते चेत् प्रकृतिभावं कर्तुमेव न शक्नोति तर्हि एवञ्च कृत्वा अस्मिन् सूत्रे प्लुतस्य प्रकृतिभावविधानं व्यर्थं भवति तद् व्यर्थं जातमिति कृत्वा किं करोति ज्ञापयति किं ज्ञापयति प्लुतः प्रकृत्या इत्यत्र प्लुतस्य प्रकृतिभावं यत् शास्ति तद् ज्ञापयत्याचार्यः सिद्धः प्लुतः स्वरसन्धिषु इति किं ज्ञाप्यते
सह त्रिपाद्यां वर्तमानोऽपि प्लुतः सपादसप्ताध्यायीस्त स्वरसन्धिविधायकसूत्रं प्रति सिद्धः भवति इति ज्ञाप्यते। अयि भोः किमपि ज्ञापनीयं चेत् किमपि कारणमपेक्षितम्। एवं सम्बन्धः कश्चन अपेक्षितः। यथा तत्र देवदत्तः पीनः दिवा न भुङ्क्ते, तत्र एतत् मीमांसकानां अनन्तरम् एवमेव वेदान्तिनां च अर्थापत्तिप्रमाणमिति कल्प्यते। अर्थापत्तिः इति किञ्चित् प्रमाणान्तरं, यथा प्रत्यक्ष उपमान अनुमान शब्द इति रूपेण सन्ति, तद् अर्थापत्तिरपि। तत्र किं क्रियते? पीनो देवदत्तो दिवा न भुङ्क्ते इत्यत्र रोगस्य अभावे सति भोजनादेरभावे पीनत्वं भवितुं नार्हति, स्थूलः भवितुं नार्हति। तेन किं क्रियते? अनुपपत्या, पीनत्वस्य भोजनं विना अनुपपत्या रात्रिभोजनं कल्प्यते। सः दिनेन भुङ्क्ते, सूर्यसत्त्वेन भुङ्क्ते चेदपि रात्रौ सम्यक् भुङ्क्ते, अतः स्थूलः जातः इति। एवमेव अत्रापि भोः यदि प्लुतः कदापि न ज्ञायते प्रकृतिभावविधायकस्य सूत्रस्य कृते चेत् प्लुतमुद्दिश्य किमर्थं भो प्रकृतिभावः वक्तव्यः? प्लुतः न ज्ञायते, प्रकृतिभावं कर्तुं कदापि न शक्नोति चेत् पुनः प्रकृतिभावः भवति भवति इति शतवारम् उक्त्वापि किं नास्ति, कुत्रापि प्रकृतिभावस्य कार्यं न सिद्ध्यति। तर्हि प्लुतस्य उद्देश्येन प्रकृतिभावविधानं व्यर्थं भवति। तद् व्यर्थं सत् किं ज्ञापयति? सिद्धः प्लुतः स्वरसन्धिषु इति ज्ञापयति। एतेन किं सिद्धं, किं प्राप्तम् इत्युक्ते सर्वः अपि प्लुतः स्वरसन्ध्यर्थं सिद्धः भवति। स्वरसन्धिर्नाम न केवलं प्रकृतिभावः, सवर्णदीर्घः गुणः यः कश्चित् स्वरन्निमित्तीकृत्य जायमानः। तर्हि सिद्धः प्लुतः स्वरसन्धिषु। अत्र इदानीम् आगच्छ कृष्णा अत्र गोश्चरति इत्यत्र कृष्णा इति प्लुत अकारस्य अत्र इति अकारे परतः अकः सवर्णे दीर्घः इत्यनेन सवर्णदीर्घः प्राप्नोति। एवं सवर्णदीर्घे प्राप्ते किमारभ्यते? प्लुतः प्रगृह्य अचि नित्यम् इत्यारभ्यते। तर्हि अयं प्लुतः अस्ति, सः अचि परतः किं भवति? प्रकृत्या भवति, अस्य सन्धिर्न भवति इति किं क्रियते? सवर्णदीर्घं बाधित्वा प्रकृतिभावः कर्तुं शक्यते। अतः किं क्रियते? सिद्धः प्लुतः स्वरसन्धिषु इति ज्ञाप्यते। अत्र कारणं यच्छति, कथं कृत्वा ज्ञापकम् प्रश्नं पृष्ट्वा उत्तरमस्ति सतो हि कार्यिणः कार्येण भवितव्यम् इति। किमस्ति? गृहे केचित् अतिथयः आयान्ति इति मात्रेण माता अधिकं पाकं कृत्वा न रक्षति। सत्यं वा? ते आयान्ति इति मात्रेण पाकः न क्रियते, ते भोजनार्थमपि भवन्ति इति यदि ज्ञानं तर्ह्येव अस्माभिः किं क्रियते? अतिथीनां कृतेपि पाकः क्रियते। एवमेव अत्रापि सतो हि कार्यिणः कार्येण भवितव्यम्। यः कश्चित् कार्यं प्राप्तुं योग्यः तत्र अस्ति चेदेव कार्यं विधातुं शक्यते। यथा तत्र भोजनं, कश्चित् भोक्ता अस्ति चेदेव पाकनिर्माणरूपकार्यं तत्र कर्तुं शक्यते। सत्यं वा? अथवा भोक्तरि कश्चिदिदानीं बुभुक्षितः अस्ति चेदेव तस्मै भोजनादिपरिवेषणं कर्तुं शक्यते। यतोहि तत्र भोजनकर्तृत्वमस्ति, सः इच्छति भोक्तुम्। एवमेव अत्रापि कश्चित् प्रकृतिभावं प्राप्तुं योग्यः प्लुतः पूर्वं सिद्धः चेदेव तस्य कृते प्रकृतिभावः विधातुं शक्यते। यदि प्लुतः इति कश्चित् अस्ति इति ज्ञानमेव नास्ति तर्हि किं कर्तुं न शक्यते? प्रकृतिभावः विधातुं न शक्यते। अत्र समन्वयं दर्शयामि। सतो हि सन् इति शब्दस्य वर्तमानः इत्यर्थः, सन् सन्तौ सन्तः।
तर्हि सतः हि कार्यिणः कार्यिणः इत्युक्ते यस्य कार्यं भवति सः कार्यी स्थानी इत्यर्थः। तर्हि सतो हि कार्यिणः कार्येण भवितव्यं कार्यं प्रकृते प्रकृतिभावः तस्मात् सतो हि कार्यिणः कार्येण भवितव्यम् इति न्यायं मनसि निधाय प्लुतः सिद्धश्चेदेव अस्माभिः प्रकृतिभावः कर्तुं शक्यते इति कृत्वा अत्र पाणिनिः किं करोति प्लुतमुद्दिश्य प्रकृतिभावं वदति तेन वयम् अवगच्छामः त्रिपाद्यां वर्तमानोऽपि प्लुतः सिद्धः भवति। त्रिपाद्यां वर्तमानोऽपि प्लुतः असिद्धकाण्डे वर्तमानोऽपि प्लुतः स्वरसन्ध्यर्थं सिद्धः भवति इत्यपगम्यते। अत्र इतोप्येकः प्रश्नः भवति, भोः सूत्रं किं प्लुतः प्ररिह्या अचिनित्यम् अनेन किं क्रियते प्रकृतिभावः क्रियते। तर्हि प्रकृतिभावार्थं प्लुतः सिद्धः इति उच्यताम्। स्वरसन्ध्यर्थं प्लुतः सिद्धः इति बहुदीर्घं ज्ञापकं किमर्थं स्वीकर्तव्यं स्माल् उच्यतां लघु उच्यतां। तर्हि प्रकृतिभावार्थं प्लुतः सिद्धः भवति इत्युच्यतां सर्वेषां स्वरसन्धीनां कृते सिद्धः भवति इति किमर्थम् उच्यते इति। भोः सम्यक् चिन्तया इति सः वदति मां किमर्थं सम्यक् चिन्तनीयं प्रकृतिभावः किमर्थम् आरब्धः स्वरसन्धेः बाधनार्थम् आरब्धः। राम अत्र इत्यवस्थाय राम आह इत्यावस्थायां कुतश्चित् यदि अन्यः सन्धिः नैव प्राप्तः तत्र पुनः प्रकृतिभावमुक्त्वा किमपि प्रयोजनं नास्ति। प्रकृत्या भवनमित्युक्ते किं सन्ध्याभावसाधनं। तर्हि सन्ध्याभावः यदि प्लुतः स्वरस्य कृते स्वरसन्धीनां कृते सिद्धः नास्ति तर्हि तत्र सन्धिर्न प्राप्नोति। सन्धिर्न प्राप्नोति चेत् तत्र किं नास्ति प्रकृतिभावः विधातव्योऽपि नास्ति। अतः सम्यक् विचिन्त्य भाष्यकारः किं ज्ञापयति सर्वोऽपि प्लुतः कृत्स्नस्य स्वरसन्धेर्विषये सिद्धः भवति इति वदति। इदानीं पूर्वं गत्वा पश्यामः यदि सर्वः अपि प्लुतः स्वरसन्ध्यर्थं सिद्धः भवति तर्हि अत्रापि सन्धिः कः प्रकृतिभावविघातः इति कश्चित्। तस्मिन् कर्तव्ये प्लुतः सिद्धः भवति। प्लुतः सिद्धः भवति चेत् तत्राकपकप्रगृह्यसंज्ञां प्रत्यपि सः सिद्धः भवति चेत् एतद्वाक्यं वक्तुं न शक्यते। असिद्धः प्लुतः इति वक्तुं न शक्यते यतोहि सिद्धः प्लुतः प्लुतस्य सिद्धत्वात् इदानीं किं प्राप्नोति प्लुतस्य प्ररिह्यसंज्ञायाः अभावः प्राप्नोति इति प्रसङ्गः अर्थः। इदानीं तत्रैव एवं भवति खलु सर्वत्र एवमेव भाष्ये एवमेव भवति। पञ्चषड् जनाः पुरतः श्रोतारः सन्ति तत्र एकः पृष्टवान् तपरकरणं किमर्थमिति तस्य समाधानत्वेन कथनकाले अस्माभिः किं कृतम् एतदुक्तं सिद्धः प्लुतः स्वरसन्धिषु इति ज्ञाप्यते इति उक्तं। तावता अपरः पृच्छति किमेतस्य ज्ञापने प्रयोजनम्। भोः प्लुतः प्रख्याचिनित्यमित्यत्र प्लुतग्रहणसामर्थ्यात् प्रकृतिभावं प्रति अथवा कृत्स्नस्य स्वरसन्धेर्विषये अयं प्लुतः सिद्धः भवति इति ज्ञापनस्य किं प्रयोजनम्। अत एव अहमपि तदेव उक्तवान्। पश्यन्तु प्रकृतिभाव एव आश्रयात् सिद्धत्वमस्तु इति प्रश्नः। अर्थात् भवन्तः प्रकृतिभावविषये एव अयं सिद्धः भवतु इति वदन्तु केवलं सर्वत्र स्वरसन्धेर्विषये सिद्धः भवतु इति न वदन्तु इति प्रश्नः। किं प्रयोजनं किमेतस्य ज्ञापने प्रयोजनम् इति पृच्छति। तस्य उत्तरं भाष्यकारः प्रकटयति अप्लुतादप्लुते इत्येतन्न कर्तव्यं भवति इति। एतदेकं सूत्रमस्ति। अतोरोरप्लुतादप्लुते इति किञ्चित् सूत्रमस्ति। एतत् सूत्रं श्रुतमिति भावयामि। लघुसिद्धान्तकौमुद्यामपि एतत् सूत्रमस्ति एव यथेच्छ। कश्चित् किञ्चित् एतस्य विषये निरूपणं करोति वा ईषदि वा किं वदति सूत्रमिति।
महोदय हलसन्धिप्रकरणे भवान् हाँ हलसन्धिप्रकरणे आगच्छति वा अथवा विसर्गसन्धिप्रकरणे आयाति वा? विसर्गसन्धि। लघुसिद्धान्तकौमुद्यां विसर्गसन्धिप्रकरणे इदं सूत्रम् आगतमस्ति। हा किं करोति एतत् सूत्रम्? एतत् उत्वविधायकं सूत्रम्। रु इत्यस्य स्थाने उ इति आदेशविधायकं सूत्रम्। यथा उदाहरणं वक्तव्यं चेत् शिवोऽत्र इति वक्तुं शक्यते। शिवर अत्र अत्र वाक्यावधिक अन्वाख्यानपक्षः इति स्वीकर्तव्यं भवति। अत्र विसर्गसन्धेः कृते पदं पदं निष्कास्य रूपसिद्धिः न क्रियते, पूर्णं वाक्यं संस्थाप्य रूपसिद्धिः क्रियते इति पक्षः। भवतु क्रमान्तरे लभ्येते सः अंशाः प्राप्यन्ते। कथं भवति? शिवः इति प्रथम एकवचनं, तस्य रूपसिद्धौ शिवसु अत्र इति वर्तते इति चिन्त्यताम्। तर्हि शिवसु सशेषो रुः इत्यनेन रुत्वे शिवरु अत्र इति जातम्। शिव इत्यत्र ह्रस्वः अकारः अस्ति, तस्य अग्रे वर्तमानस्य रु इत्येतस्य स्थाने उ इति आदेशः भवति। पुरतः अकारे परतः इति वदति एतत् सूत्रम्। ह्रस्व अकारात् परस्य रु इत्येतस्य उकारः भवति ह्रस्व अकारे परतः इति फलितः अर्थः। तर्हि एतद् इदानीं कथं भवति? हरि रु इत्यस्य स्थाने उ, तर्हि हरि उ अत्र गुणः हरिण शिव उ अत्र शिवो अत्र अत्र प्रकृति एवं पूर्वरूपं शिवोऽत्र इति रूपं सिद्ध्यति। अत्र सूत्रे पदद्वयमस्ति, पश्यन्तु किञ्चित् तत्र विभागं कुर्वन्तु। अतः अप्लुतात् रोः, अतः रोः अप्लुतात् अप्लुते अति इति एवं सर्वमस्ति। तत्र पश्यन्तु, इतोपि तत्र विश्लेषणं कर्तव्यं भवेत्। मम वक्तव्यांशः कः इत्युक्ते, अतः इति पञ्चम्यन्तं पदम्, अतिः इति सप्तम्यन्तं पदम्, अति इति सप्तम्यन्तम्। एवमेव अप्लुतात् इत्यपि पञ्चम्यन्तं पदम्, अप्लुते इत्यपि सप्तम्यन्तं पदम्। एतद्वयं जानीमः, पञ्चम्यन्तं सर्वदा प्राग्भवति, सप्तम्यन्तं पुरतः भवति। तर्हि सप्तम्यन्तेन निर्दिष्टस्य पूर्वं कार्यं, पञ्चम्यन्तेन निर्दिष्टस्य परं कार्यं। सत्यं वा? तर्हि अत्र पञ्चम्यन्तद्वयमस्ति, सप्तम्यन्तद्वयमस्ति। अत्र प्रश्नः कः भवति? अत् इति तपरकरणं कृतमस्ति, अतः इत्यत्र अत् इति तपरकरणं। तर्हि तपरकरणस्य किं प्रयोजनम् इति प्रश्ने अतत्कालस्य व्यावृत्तिः ह्रस्वः अयमकारः माहेश्वरसूत्रे वर्तते। तर्हि माहेश्वरसूत्रे वर्तमानः अकारः सवर्णान् गृह्णाति। सः सवर्णान् गृह्णाति चेत् किं भवति? सर्वेषां प्लुतदीर्घाणामपि परतः प्लुतः उकारादेशः प्राप्नोति, तन्न भवेदित्येतदर्थं तपरकरणं क्रियते। भोः, तपरकरणेन एव यथा दीर्घस्य व्यावृत्तिर्भवति तद्वत् प्लुतस्यापि व्यावृत्तिः भवितुमर्हति। एवमेव अति इत्यत्र तपरकरणेनैव यथा दीर्घस्य व्यावृत्तिर्भवति तद्वत् प्लुतस्यापि व्यावृत्तिर्भवितुमर्हति। तर्हि तपरकरणसामर्थ्येन एव उभयत्रापि प्लुतस्य व्यावृत्तौ सम्भवति सति सूत्रं कथं कर्तव्यमासीत् पाणिनिना? अतः रोः अति इति कर्तव्यमासीत्। अतोरोरति इति किमपि कर्तव्यमासीत्, अथवा अतः रोः उः अति इति वा किमपि कर्तव्यमासीत्। अप्लुतादप्लुते इति पदं नैव अपेक्षितमासीत्। किमर्थम्? अत्तिति तपरकरणं कृतमस्ति। तर्हि तपरकरणसामर्थ्यादेव किं भवति? दीर्घप्लुतयोर्व्यावृत्तिः सिद्ध्यति। परन्तु पाणिनिः किं करोति? तपरकरणं कुर्वन्नपि पुनः अप्लुतात् अप्लुते इति पदं तत्र पठति। तस्य किं प्रयोजनम् इति प्रश्ने तत्र व्याख्यानं दीक्षितेन्द्रेण कृतं कौमुद्यां।
अत्तित्यत्र अकारस्य तपरकरणेन प्लुतस्य व्यावृत्तिः न प्राप्नोति। किमर्थं न प्राप्नोति भोः? प्लुतः सिद्धः नास्ति। तपरस्तत्कालस्येति सूत्रं सपादसप्ताध्याय्यामस्ति। प्लुतविधानं तावत् त्रिपाद्यां वर्तते। तर्हि प्लुतः जातः इत्येव तपरस्तत्कालस्येति सूत्रं न जानाति। न जानाति चेत् प्लुतविषयकज्ञानाभावात् तपरकरणेन प्लुतस्य निवारणं कर्तुं न शक्नोति। यदि प्लुतस्य निवारणं कर्तुं न शक्नोति तर्हि प्लुतनिवारणार्थं पुनः अप्लुतात् इति वक्तव्यं भवति। एवमेव अप्लुते इत्यपि वक्तव्यं भवति। अयि भोः, अप्लुतादप्लुते इति पुनः ग्रहणं क्रियते चेत् तपरकरणस्य किं प्रयोजनम् इति चेत् न केवलं ह्रस्वः प्लुतः इति वर्णद्वयमेव, मध्ये दीर्घोऽपि अस्ति। तर्हि तपरकरणं दीर्घस्य व्यावृत्त्यर्थं चरितार्थं तत् एकत्र प्रयोजनं लब्धं चेत् अन्यत्र कार्यं कोऽपि न करोति। यथा अहम् अद्य प्रातराशार्थं किमपि भोजनं लब्धं भुक्तवान्, पुनः अहं भोजनं करोमि इति गच्छामि वा? न। तद्वदत्रापि अकारस्य तपरकरणेन दीर्घस्य व्यावृत्त्या तच्चरितार्थं, तस्मात् प्लुतव्यावृत्त्यर्थं श्रमं न करोति। एवञ्च प्लुतस्य व्यावृत्तिः न सिद्ध्यति। प्लुतस्य व्यावृत्तिः न सिद्ध्यति इति कृत्वैव पाणिनिना किं कृतम्? अतोरोः अप्लुतात् अप्लुते इति पदद्वयं गृहीतम्। एवम् अप्लुत अप्लुत इति पदद्वयं निषेधार्थं गृहीतमिति कृत्वैव प्लुतपद उच्चारणसामर्थ्यात् प्लुतः सिद्धः भवति एतत् सूत्रस्य कृते इति स्वीक्रियते। तर्हि अप्लुतादप्लुते इति पदद्वय उच्चारणसामर्थ्यात् अतोरोरप्लुतादप्लुते इति सूत्रस्य कृते प्लुतः सिद्धः भवति। प्लुतः सिद्धः भवति इति कृत्वा तस्य व्यावृत्त्यर्थम् अप्लुत इति निषेधः अपि क्रियते। तच्चरितार्थं भवति इति सिद्धान्तकौमुद्यां व्याख्यानं कृतम्। भाष्यकारः किं वदति? यदि सिद्धः प्लुतः स्वरसन्धिषु इत्युच्यते, सिद्धः प्लुतः स्वरसन्धिषु इति यदि उच्यते तर्हि अतोरोरप्लुतादप्लुते इत्यत्र अप्लुतादप्लुते इति वक्तव्यमेव नास्ति। किमर्थं वक्तव्यं नास्ति? एषापि अत्र स्वरसन्धावेव अन्तर्भवति। उकाररूप आदेशविधायिकी एषा। तर्हि उकाररूप आदेशविधानसन्दर्भे सिद्धः प्लुतः सन्धिषु, तर्हि सिद्धः भवति चेत् अत् इति तपरकरणेनैव प्लुतस्यापि व्यावृत्तिर्भवति। पश्यन्तु, अत्र लिखति कैयटः, सिद्धे हि प्लुते अतः अति इति तपरत्वादेव तपरत्वात् एव उत्व अप्रसंगः। तर्हि तपरकरणेनैव प्लुतस्य व्यावृत्तिः सिद्ध्यति। अतः प्लुतस्य उत्वं प्लुते परतः अथवा प्लुतात् परस्य वा उत्वं न प्राप्नोति इत्युक्तम्। यथा तिष्ठतु पय अग्निदत्त इत्यत्र तिष्ठतु पयः, पयः इत्यत्र अत्र अस्ति रुः, अग्निदत्त अकारः प्लुतः अस्ति पुरस्तात्, अतः किं न भवति? अत्र उत्वन्न भवति। अथवा आगच्छ कृष्ण, तत्र कृष्ण इत्यत्र लोपो भवति। तर्हि तादृशम् उदाहरणं द्रष्टव्यं यत्र सम्बोधनेपि विसर्गः लभ्यते अथवा सुलभ्यते। तर्हि एतादृशेषु उदाहरणेषु उत्वव्यावृत्तिः तपरकरणेनैव सिद्धा इति कृत्वा पुनः किं कर्तव्यं नास्ति? अप्लुतादप्लुते इति वक्तव्यं नास्ति। अतः किं ज्ञाप्यते? सिद्धः प्लुतः स्वरसन्धिषु इत्येव ज्ञाप्यते, न तु सिद्धः प्लुतः प्रकृतिभावे इति। सिद्धः प्लुतः प्रकृतिभावे इत्युच्यमाने अस्मिन् सूत्रे अप्लुतादप्लुते इति ग्रहणीयं भवति स्म। इदानीम् एतद् न कर्तव्यं भवति इति लाघवं सिद्ध्यति। यतोहि वयं लाघव इच्छुकाः, एकमात्रा लाघवमपि इच्छामः इति कृत्वा अत्र पदद्वयलाघवं, पदद्वयम् इत्युक्ते समासः अपि अस्ति। अप्लुत इति नञ् समासः, तेन सह अप्लुते इत्यपि नञ् समासः। तर्हि एतादृश बृहत् शब्दस्य लाघवं सिद्ध्यति। अतः किं कुर्मः? सिद्धः प्लुतः स्वरसन्धिषु इति वदामः इति प्रश्ने सम्यक् भवता यदुक्तं तदुत्कृष्टं, परन्तु भवता उक्तेन समाधानेन मया यत्र पृष्टं
तत्र समाधानं भवति वा? मम प्रश्नः कुत्र अस्ति? ईदूदे द्विवचनं प्ररह्यम् इत्यत्र अस्ति मम प्रश्नः। स्वरसन्धो सिद्धो वा प्रकृतिभावे सिद्धो वा इति विषये मम प्रश्नः एव नास्ति। तपरस्तत्कालस्य इत्यत्र भवता तपरकरणं कृतमस्ति इति कृत्वा तत्कालव्यावृत्या किं प्राप्नोति? प्लुतस्य प्ररह्यसंज्ञा न प्राप्नोति इति पृष्टे मया किमुक्तं? संज्ञाविधानसन्दर्भे प्लुतः असिद्धः इति कृत्वा प्लुतस्यापि प्रगृह्यसंज्ञा सिद्ध्यति इति मया उक्तं। भवता तस्य समाधानं वक्तुम् उद्युक्तस्य मुखात् किं निःसृतं? सन्धौ स्वरसन्धौ प्लुतः सिद्धः इति निःसृतं। मम विवक्षा इदानीं स्वरसन्धिविषये नास्ति। ईदूदे द्विवचनं प्ररह्यमिति स्वरसन्धिविधायकं सूत्रं नास्ति भोः, संज्ञाविधायकं सूत्रमस्ति इति वदति सः। प्ररह्य संज्ञाविधायकं सूत्रम् अत्र वदतु भवान्, स्वरसन्धिविषये न गच्छतु इति चेत् तदेव पृच्छति। पश्यन्तु, किमतो यत् सिद्धः स्फुलितः स्वरसन्धिषु किं साधितं भवता? सिद्धः प्लुतः स्वरसन्धिषु इत्युक्त्वा किं साधितं? मया सन्धिविषये न उच्यते। संज्ञाविधौ असिद्धः। भोः, सिद्धः प्लुतः सन्धिषु, अत्र तु संज्ञाविधि, अत्र तु सिद्धो न भवति प्लुतः। तस्य असिद्धत्वात् तत्कालाः एव भवन्ति। अतः प्लुतः कृतश्चेदपि ईदूदे द्विवचनं प्ररह्यमिति सूत्रस्य दृष्ट्या प्लुतः असिद्धः एव। प्लुतस्य असिद्धत्वात् प्लुतस्यैव प्रगृह्यसंज्ञा सिद्ध्यति। प्लुतस्यैव प्रगृह्यसंज्ञायां सिद्धायां प्लुतं दृष्ट्वा दीर्घः अयम् इति विचिन्त्य, प्लुतस्य कृते न करोति एतत् सूत्रं, प्लुतं तत्र प्लुतमपि दीर्घत्वेन पश्यत् शास्त्रं किं करोति? प्लुतस्य कृतेपि दीर्घबुद्ध्या एव प्ररह्यसंज्ञां यच्छति, येन प्रकृतिभावः सिद्धो भवति। तस्मात् तपरकरणे सति न कोऽपि दोषः इत्युक्ते पुनः भाष्यकारः वदति संज्ञाविधौ च सिद्धः इति। एतं भागम् अहं किञ्चित् श्वः वक्ष्यामि, यतोहि संज्ञाविधौ सिद्धः इति अयं विचारः यदा द्रष्टव्यः तदानीं